नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं चंपुकाव्यस्य द्वादशभागस्य विषये आलोचनां करिष्यामः। एतस्य द्वादशभागस्य नाम भवति रामानुजचम्पूः रामानुजाचार्याः। तर्हि अयान्तु विषयारम्भं कुर्मः। रामानुजचम्पूः चम्पूकाव्यं भवति। रामानुजचम्पूकाव्यस्य रचयिता रामानुजः अस्ति। रामानुजाचार्यः तमिळदेशे जनिम् अलभत। रामानुजाचार्यः विशिष्टाद्वैतवेदान्तस्य प्रवर्तकः अभूत्। रामानुजचम्पूकाव्ये रामानुजस्य चरित्रं चित्रितमस्ति। रामानुजचम्पूग्रन्थः 1660 क्रिस्ताब्दे रचितः आसीत्। रामानुजस्य कालः सप्तम शताब्दी भवति। रामानुजचम्पू रामानुजाचार्यस्य ये अनुयायिनः आसन् ते एव अनुयायिनः 1660 तमे ख्रीष्टाब्दे रचितवन्तः आसन्। रामानुजचम्पूकाव्ये नायकः रामानुजः भवति। रामानुजः वैष्णव धर्मानुयायी आसीत्। रामानुजचम्पूग्रन्थे प्रधानः रसः शान्तरसः भवति। रामानुजचम्पूकाव्ये प्रधाना रीति वैदर्भी भवति। रामानुजचम्पूकाव्ये प्रधानगुणः प्रसादगुणः अस्ति। रामानुजचम्पूकाव्ये मुख्यालङ्कारः अनुप्रासालङ्कारः भवति। अद्य एतावत्पर्यन्तं द्वादशभागस्य विषये वयम् आलोकपातं कृतवन्तः। श्वः त्रयोदशभागस्य विषये आलोकपातं करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।